श्रीमन्नारायणीयम् दशतम् नैन्टी सेवेन् त्रैगुण्याद्भिन्नरूपम् भवति हि भुवने हीनमध्योत्तमम् यत् ज्ञानम् श्रद्धा च कर्ता वसतिरपि सुखम् कर्म चाहारभेदाः त्वत्क्षेत्रत्वन्निषेवादितु यदि अपुनस्तत्परम् तत्तु सर्वम् प्रापुर्नैर्गुण्यनिष्ठम् तदनुभजनतो मङ्क्षुसिद्धो भवेयम् त्वय्येव न्यस्तचित्तसुखमयि विचरन् सर्वचेष्टास्त्वदर्थम् त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यो विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादिदोष सततमखिलभूतेषु सम्पूजये त्वाम् त्वद्भावो यावदेषु स्फुरति न विशदम् तावदेवम् ह्युपास्तिम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्वयोहम् चरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रसृतस्य प्रणाशः मम प्रदिशमविभो भक्तिमार्गम् मनोज्ञम् तम् चैनम् भक्तियोगम् द्रढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यम् तव चरणमहो भेषजायेव दुग्धम् मार्गण्डेयो हि पूर्वम् गणकनिगदितद्वादशाब्दायुच्चैः सेवित्वा वत्सरम् त्वाम् तव भटनिवहैर्द्रावयामास मृत्युम् मार्गण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रा तीरे निन्ये तपस्यन्नलसुखरति षक्तुमन्वन्तराणि देवेन्द्रः सप्तमस्तम् सुरैवति मरुन्मन्मथैर्मोहयिष्यन् योगोष्म पृष्यमाणैर्न तु पुनरशकत् त्वज्जनम् निर्जयेकः प्रीत्या नारायणाख्यस्त्वमथ नरसखः प्राप्तवानस्य पार्श्वम् तुष्ट्यातोष्टूयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुम् मायाम् त्वदीयाम् किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिघ्नस्तदपि मृगयते नूनमाश्चर्यहेतोः या ते त्वय्याशु वाता कुलजलजगलत्तो सप्तार्णोर्नाशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटीः दीनः प्रैक्षिष्टदूरम् वटदलशयनम् कञ्चिदाश्चर्यबालम् त्वामेव श्यामलाङ्गम् वदनसरसिजन्यस्तपादाङ्गुळीकम् दृष्ट्वा त्वाम् पुष्टरो मा त्वरितमभिगतस्प्रष्टु कामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलम् दृष्टवान् इष्टपौघम् भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षितस्तत्कटाक्षैः मोदाेष्टुकामस्त्वयिपि हित तनौ स्वाश्रमे प्राग्वदासीत् गौर्या तदग्रे पुरभिदथ सिद्धान्येवास्य दत्त्वा स्वयमयमजरा मृत्युताबीङ्गतोऽभूत् एवम् त्वत्सेवयैव स्मरवि कुरपि स प्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वम् ननु स कलनीयन्तेति सुव्यक्तमासीत् त्रंशेऽस्मिन् सत्यलोके विधिहरिकुरभिन्मन्दिरान्यूर्ध्वमूर्ध्वम् तेभ्योऽप्यूध्वम् तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वम् कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि माम् सर्वरोगात् करारविन्देन पदारविन्दम् मुखारविन्दे विनिवेशयन्तम् वटस्य पत्रस्य पुटेशयानम् बालम् मुकुन्दम् मनसा स्मरामि श्रीहरये नमः